संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। इससे पूर्व पाठों में हम शत्रु प्रत्यांत रूपों के बारे में अध्ययन कर रहे थे। इस पाठ में हम उसी के बारे में थोड़ा सा और अध्ययन करेंगे और आगे आपको शानच प्रत्यांत रूपों के बारे में जानकारी देंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। भवन्तः शत्रु प्रत्यय विषये सम्यक् ज्ञातवन्तः। एकवारं पुनः स्मरामः। बालकः मार्गे गच्छन् पतति। फलं वृक्षतः पतत् अस्ति। बालकाः क्रीडाङ्गणे क्रीडन्तः सन्ति। बालिकाः गायन्त्यः नृत्यन्ति। सः चायं पिबन् चिन्तयति। एतादृशानि वाक्यानि भवन्तः जानन्त्येव। इदानीं वदन्ति वा? रमेशः क्रीडन् क्षीरं पिबति। उत्तमम्। रामः लिखन् निद्राति। उत्तमम्। कृष्णः शृण्वन् दृश्यं पश्यति। उत्तमम्। रमा गच्छन्ती हसति। गिरीशः पश्यन् नृत्यति। सरस्वती वीणावादनं कुर्वती गायति। उत्तमम्। बुद्धिमान् चिन्तयन् वदति। बहु उत्तमं। सम्यक् ज्ञातवन्तः। इदानीं कानिचन वाक्यानि लिखामि, भवन्तः अवलोकयन्तु। बालकः वन्दमानः अस्ति। अत्र 4 वाक्यानि सन्ति। एतानि क्रमशः पठामः। पठामः। बालकः वन्दमानः अस्ति। शिशुः वर्धमानः अस्ति। वृक्षः कम्पमानः अस्ति। पक्षी डयमानः अस्ति। समीचीनम्। वन्दमानः, वर्धमानः, कम्पमानः, डयमानः एतानि अत्र विशिष्टानि पदानि। वन्दमानः इत्यत्र धातुः वन्द, वन्दते इति आत्मनेपदरूपं भवति। यथा परस्मैपदिनां धातूनां शत्रुप्रत्ययः भवति, तथैव आत्मनेपदीनां धातूनां शानच् प्रत्ययः भवति। यथा अत्र उदाहरणमस्ति। वन्दमानः इत्यत्र धातुः वन्द, एतत् आत्मनेपदम्, अतः अत्र प्रत्ययः शानच् प्रत्ययः। यदा शानच् प्रत्ययः भवति वन्द धातोः तदा रूपं वन्दमानः। एवमेव वर्धमानः इत्यत्र धातुः अस्ति वर्ध, एषः धातुः आत्मनेपदम्। एतस्य यदा शानच् प्रत्ययः भवति तदा रूपं भवति वर्धमानः। एवमेव कम्पमानः इत्यत्र धातुः अस्ति कम्प, एषः धातुः आत्मनेपदमस्ति। एतस्य यदा शानच् प्रत्ययः भवति तदा रूपं कम्पमानः। एवमेव डयमानः इत्यत्र डीङ् इति धातुः। डीङ् इत्यस्य यदा शानच् प्रत्ययः भवति तदा रूपं डयमानः। इदानीं वयं ज्ञातवन्तः आत्मनेपदीनां धातूनां शानच् प्रत्ययः भवति इति। इन वाक्यों में कंपमान, वर्धमान, डयमान, भाषमान ऐसे जो रूप हैं वह शानच् प्रत्यांत रूप हैं। जैसे परस्मैपदी धातुओं को शत्रु प्रत्यय जोड़ा जाता है, वैसे ही आत्मनेपदी धातुओं को शानच् प्रत्यय जोड़ा जाता है। बालकः कंपते, बालक कांप रहा है। शिशुः वर्धते, शिशु बढ़ रहा है। पक्षी डयते, पक्षी उड़ रहा है। इन वाक्यों में इसका प्रयोग इस तरीके से होता है। एकम् अभ्यासं कुर्मः। अहम् आत्मनेपदी धातूनाम् आवलिं पठामि। तस्य भवन्तः शानच् प्रत्ययान्तं रूपं वदन्ति। यथा वन्दते, वन्दमान एवं वक्तव्यम्। डयते, डयमान। विद्यते, विद्यमान।
प्रकाशते प्रकाशमान एधते एधमान सेवते सेवमान याचते याचमान पलायते पलायमान शोभते शोभमान कंपते कंपमान लज्जते लज्जमान मोदते मोदमान स्पंदते स्पंदमान ऊहते ऊहमान सहते सहमान जायते जायमान। इदानीम् एतेषां प्रयोगः वाक्ये कथं भवति इति पश्यामः। यथा बालकः विद्यालये लज्जमानः अस्ति, सः आसन्दे विराजमानः अस्ति, शिक्षकः वेदिकातः भाषमाणः अस्ति। एतादृशानि वाक्यानि वयम् इदानीं वदामः। वदतु। बालकः देवं वन्दमानः अस्ति। सभायाम् अध्यक्षः शोभमानः अस्ति। उत्तमम्। राजा भ्राजमानः अस्ति। उत्तमम्। गायकः आसने विराजमानः अस्ति। सेवकः सेवमानः अस्ति। शिशुः एधमानः अस्ति। शिवः कैलासे शोभमानः अस्ति। संशयः जायमानः अस्ति। चन्द्रः आकाशे भासमानः अस्ति। सः कष्टं सहमानः अस्ति। उत्तमम्। शानच प्रत्यांत रूपों का वाक्य में प्रयोग कैसे करना है ये तो आप जान ही गए होंगे। इदानीम् अहं त्रीणि वाक्यानि कृष्णफलके लिखामि। अत्र त्रीणि वाक्यानि सन्ति। एतेषां विश्लेषणं कुर्मः। बालकः इति पुल्लिङ्गशब्दः, तस्य पुरतः शानजन्तरूपम् अस्ति। यदा शानजन्तरूपम् अस्ति अत्र लिखितमस्ति वर्धमानः इति। वयम् अवलोकितवन्तः बालकः इति पुल्लिङ्गशब्दः, शानजन्तरूपमपि वयं पुल्लिङ्गे एव लिखितवन्तः। एवमेव बालिका इति स्त्रीलिङ्गरूपं, तथैव शानजन्तरूपं पुरतः लिखितमस्ति, स्त्रीलिङ्गरूपमेव लिखितमस्ति। वर्धमाना, बालिका वर्धमाना। एवमेव फलम् इति नपुंसकलिङ्गशब्दः, तस्य पुरतः शानजन्तरूपं लिखितमस्ति, वर्धमानं, नपुंसकलिङ्गे एव अस्ति। एवं बालकः वर्धमानः, बालिका वर्धमाना, फलं वर्धमानम्। अत्र बालकः इति विशेष्यं, वर्धमानः इति विशेषणं। बालक इत्यस्य पुल्लिङ्गरूपं, तथैव वर्धमान इत्यस्यापि पुल्लिङ्गरूपमेव अस्ति। कारणं विशेष्यस्य लिङ्गं वचनं विभक्तिं च विशेषणम् अनुसरति इति नियमं भवन्तः जानन्ति। शानजन्तरूपं सर्वदा विशेषणमेव भवति। अतः बालकः वर्धमानः। बालिका इति पदं स्त्रीलिङ्गे अस्ति, तस्य विशेषणं वर्धमाना इति स्त्रीलिङ्गे एव अस्ति। फलम् इति नपुंसकलिङ्गशब्दः, तत् विशेष्यं, विशेष्यस्य लिङ्गं नपुंसकलिङ्गं, तर्हि विशेषणस्यापि नपुंसकलिङ्गमेव भवेत् खलु। तदर्थं वर्धमानम् इति अत्र अस्ति। अतः बालकः वर्धमानः, बालिका वर्धमाना, फलं वर्धमानम्। एवं त्रयाणां वाक्यानां विश्लेषणं कृतवन्तः। अब आपने जान लिया होगा कि शानच प्रत्यांत रूप ही विशेषण बनता है और विशेषण विशेष्य के नियम अनुसार वह विशेष्य के लिंग का अनुसरण भी करता है। जैसे बालकः कंपमानः अस्ति, इस वाक्य में बालक शब्द पुल्लिंग है, इसलिए कंपमाना भी पुल्लिंग में ही आएगा। और यही नियम लागू होता है स्त्रीलिंग और नपुंसकलिंग में भी। जैसे लता कंपमाना अस्ति,
सस्यं कंपमानम् अस्ति। एवं पुल्लिंगे, स्त्रीलिंगे, नपुंसकलिंगे च शानजन्तरूपाणि कथं भवन्ति इति वयं ज्ञातवन्तः। एतद्विषये इतोपि अभ्यासम् एकं कुर्मः। वन्दते इति एकं क्रियापदम्, आत्मनेपदम्। एतस्य पुल्लिंगे वन्दमानः, स्त्रीलिंगे वन्दमाना, नपुंसकलिंगे वन्दमानम्। इदानीम् अहं पठामि, भवन्तः रूपाणि उच्चैः वदन्तु। डयते, डयमानः, डयमाना, डयमानम्। विद्यते, विद्यमानः, विद्यमाना, विद्यमानम्। प्रकाशते, प्रकाशमानः, प्रकाशमाना, प्रकाशमानम्। एधते, एधमानः, एधमाना, एधमानम्। सेवते, सेवमानः, सेवमाना, सेवमानम्। याचते, याचमानः, याचमाना, याचमानम्। प्रार्थयते, प्रार्थयमानः, प्रार्थयमाना, प्रार्थयमानम्। पलायते, पलायमानः, पलायमाना, पलायमानम्। वर्धते, वर्धमानः, वर्धमाना, वर्धमानम्। लज्जते, लज्जमानः, लज्जमाना, लज्जमानम्। समीचीनम्। एतेषां वाक्यप्रयोगः अपि कथं भवति इति पश्यामः। उदाहरणम् एकं वदामि। वन्दते, बालकः वन्दमानः अस्ति, बालिका वन्दमाना अस्ति, मित्रं वन्दमानम् अस्ति। एवं लिङ्गत्रये वाक्यत्रयं सम्यक् ज्ञातवन्तः। इदानीम् एकैकः त्रीणि वाक्यानि वदति। तत्र प्रथमवाक्यं पुल्लिङ्गशब्दयुक्तं भवति, द्वितीयं वाक्यं स्त्रीलिङ्गशब्दयुक्तं भवति, तृतीयं वाक्यं नपुंसकलिङ्गशब्दयुक्तं भवति। भवान् वदतु। सूर्यः प्रकाशमानः अस्ति, विद्युत् प्रकाशमाना अस्ति, नक्षत्रं प्रकाशमानम् अस्ति। शिशुः वर्धमानः अस्ति, लता वर्धमाना अस्ति, फलं वर्धमानम् अस्ति। वृक्षः कम्पमानः अस्ति, लता कम्पमाना अस्ति, पर्णं कम्पमानम् अस्ति। संशयः जायमानः अस्ति, समस्या जायमाना अस्ति, कष्टं जायमानम् अस्ति। रामः लज्जमानः अस्ति, सीता लज्जमाना अस्ति, कलत्रं लज्जमानम् अस्ति। सेवकः कष्टं सहमानः अस्ति, सेविका कष्टं सहमाना अस्ति, मम कलत्रं कष्टं सहमानम् अस्ति। चोरः पलायमानः अस्ति, सा पलायमाना अस्ति, तत् पलायमानम् अस्ति। गोविन्दः प्रार्थयमानः अस्ति, सीता प्रार्थयमाना अस्ति, मित्रं प्रार्थयमानम् अस्ति। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अत्र त्रिविधानि अपि वाक्यानि सन्ति। इत्युक्ते पुल्लिङ्गयुक्तवाक्यानि अपि सन्ति, स्त्रीलिङ्गयुक्तवाक्यानि अपि सन्ति, नपुंसकलिङ्गयुक्तवाक्यानि अपि सन्ति। एतेषाम् एकवारम् अभ्यासं कुर्मः। भिक्षुकः याचते, भिक्षुकः याचमानः अस्ति। एवं परिवर्त्य वदन्तु। भवान् वदतु। बालकः वन्दते, बालकः वन्दमानः अस्ति, नक्षत्रं शोभते, नक्षत्रं
शोभमानम् अस्ति। सस्यं वर्धते। सस्यं वर्धमानम् अस्ति। भक्तः प्रार्थयते। भक्तः प्रार्थयमानः अस्ति। कष्टं एधते। कष्टम् एधमानम् अस्ति। गोविन्दः वीक्षते। गोविन्दः वीक्षमाणः अस्ति। पक्षी डयते। पक्षी डयमानः अस्ति। छात्रः स्पर्धते। छात्रः स्पर्धमानः अस्ति। शिष्यः शिक्षते। शिष्यः शिक्षमाणः अस्ति। लता सहते। लता सहमाना अस्ति। समस्या जायते। समस्या जायमाना अस्ति। एषा लज्जते। एषा लज्जमाना अस्ति। मैं समझती हूँ अब तक आपने शानच प्रत्यांत रूप के बारे में पर्याप्त जानकारी प्राप्त कर ली होगी। पुण्यस्य फलमिच्छन्ति। पुण्यस्य फलमिच्छन्ति। पुण्यं नेच्छन्ति मानवाः। पुण्यं नेच्छन्ति मानवाः। न पापफलमिच्छन्ति। न पापफलमिच्छन्ति। पापं कुर्वन्ति यत्नतः। पापं कुर्वन्ति यत्नतः। पुण्यस्य फलमिच्छन्ति। पुण्यं नेच्छन्ति मानवाः। न पापफलमिच्छन्ति। पापं कुर्वन्ति यत्नतः। एतस्मिन् सुभाषिते मनुष्याणां स्वभाव वैचित्र्यं बहु सम्यक् वर्णितम् अस्ति। मनुष्याः पुण्यस्य फलम् इच्छन्ति परन्तु पुण्यकर्माणि न कुर्वन्ति। पापस्य फलं न इच्छन्ति परन्तु पापमेव आचरन्ति। इत्युक्ते पापकार्याणि एव कुर्वन्ति। एवं न व्यवहरणीयम्। यदि पुण्यस्य फलम् इच्छन्ति पुण्यं कर्म करणीयम्। यदि पापस्य फलं न इच्छन्ति तर्हि पापकर्म न करणीयम्। इस सुभाषित में मनुष्य के स्वभाव का वर्णन किया गया है। मनुष्य स्वभाव से ही पुण्य का फल तो चाहते हैं लेकिन पुण्यकर्म करना नहीं चाहते हैं। पाप के फलस्वरूप जो कष्ट उन्हें मिलता है वो उसे नहीं चाहते हैं। लेकिन आश्चर्य की बात यह है कि वह प्रयत्न करते हुए भी पाप के मार्ग का ही अनुसरण करते हैं। कहने का तात्पर्य ये कि ऐसा नहीं होना चाहिए। पुण्य का फल चाहिए तो पुण्य कर्म ही करने चाहिए और पाप का फल अगर नहीं चाहिए तो पाप कर्म बिल्कुल नहीं करने चाहिए। इदानीम् अहम् एकां कथां वदामि। कस्मिंश्चित् राज्ये कश्चन महाराजः आसीत्। सः अत्यन्तं सहृदयः, प्रजानुरागी च। तत्कारणतः सर्वेपि प्रजाजनाः सन्तोषेण आसन्। कर्मकराः अपि स्वस्वकार्ये अत्यन्तं मग्नाः आसन्। महाराजः सहृदयः इति कारणतः महाराजस्य विरोधितया एकापि वाणी न श्रुता। एकः अपि अपभाषणं न करोति स्म। परन्तु किञ्चित् कालानन्तरं शत्रुपक्षीयाः एतस्य राज्यस्य कर्मकराणां मनसि असन्तोषं जनयितुं सफलाः जाताः। कर्मकराः आन्दोलनम् आरब्धवन्तः।
महाराजस्य समीपे आगत्य उक्तवन्तः, भोः महाराज, वयं तु आदिनं परिश्रमेण कार्यं कुर्मः, परन्तु अस्माकं वेतनं न्यूनम् अस्ति। मन्त्री तु सर्वदा उपविश्य एव भवति, परिश्रमयुक्तं कार्यं न करोति, तथापि तस्य वेतनम् अधिकम् अस्ति। एवं वेतनस्य तारतम्यं न उचितं, वैषम्यं कृपया अपाकरोतु, तावत्पर्यन्तं वयं कार्यमेव न कुर्मः। एवम् उक्तवन्तः। महाराजः कर्मकराणां समाधानं कर्तुम् आगतवान्। उक्तवान्, भोः सप्ताहपर्यन्तं निरीक्षां कुर्वन्तु, सप्ताहाभ्यन्तरे भवतां समस्यानां परिहारं करिष्यामि इति उक्तवान्। सप्ताहाभ्यन्तरे एव राजभवनस्य परिसरे काचित् कुक्कुरी प्रासूत। तदा महाराजः कर्मकरम् एकम् आहूय उक्तवान्, भोः भवान् तत्र गत्वा कुक्कुर्याः शावकान् दृष्ट्वा गणयित्वा आगच्छतु इति उक्तवान्। सः कर्मकरः तत्र गतवान्, सम्यक् परिशीलितवान्, गणनां कृतवान्, पुनः प्रत्यागतवान्। आगत्य महाराजं निवेदितवान्, कुक्कुर्याः 5 शावकाः सन्ति इति। तदा महाराजः पृष्टवान्, शावकानां वर्णः कः इति। तदा कर्मकरः मौनमेव अवलम्बितवान्। तदा महाराजः उक्तवान्, पुनः गत्वा सम्यक् वर्णमपि अवलोक्य आगच्छतु। कर्मकरः गतवान्, एकैकमपि पुनः परिशीलितवान्। आगत्य महाराजं निवेदितवान्, 3 धूसरवर्णीयाः, 2 कृष्णवर्णीयौ इति उक्तवान्। महाराजः पुनः पृष्टवान्, शावकानां स्वभावः कथमस्ति इति। तदा पुनः कर्मकरः मौनमेव अवलम्बितवान्, पुनः तत्र गतवान्। एवं महाराजः यदा यदा कर्मकरः आगत्य उत्तरं वदति स्म, तदा तदा पुनः प्रश्नं पृच्छति स्म। एवम् एकैकमपि कर्मकरं सम्यक् परीक्षितवान्। सर्वेपि असफलाः जाताः। अन्ते तान् सर्वान् एकत्र उपवेशितवान्, मन्त्रिणम् आहूतवान्। भोः मन्त्रिन्, भवान् तत्र गत्वा विचार्य आगच्छतु इति तदेव कार्यं मन्त्रिणमपि महाराजः सूचितवान्। मन्त्री गतवान्, सर्वं सम्यक् अवलोकितवान्। तत्र कति शावकाः सन्ति, तेषां वर्णः कः, तेषां स्वभावः कः, तेषां स्वास्थ्यस्थितिः कथमस्ति, तेषु कुक्कुराः कति, कुक्कुर्यः कति इत्यादीनां विवरणं सम्यक् लिखित्वा महाराजाय निवेदितवान्। महाराजः सन्तुष्टः। पुनः कर्मकराणां समीपे उक्तवान्, पश्यन्तु, भवतः यत् कार्यं दत्तवान् तदेव कार्यं मन्त्रिणे अपि दत्तवान्। मन्त्री तु एकवारमेव समग्रं विवरणं विलिख्य आगत्य समर्पितवान्। भवन्तः अपि कृतवन्तः। एकवारं यदा प्रश्नं पृच्छामि पुनः मौनमेव अवलम्ब्य पुनः तत्र गच्छन्ति स्म। एवं कार्ये कौशलं दृश्यते मन्त्रिणः कार्ये, भवतां कार्ये तु कौशलं तु न आसीत्। एवं कौशलम् अवलम्ब्य वेतनस्य निर्णयः भवति। एकैकस्मिन् कार्ये अपि बुद्धिमत्ता अपि गण्यते। मन्त्रिणः बुद्धिमत्ता महती अस्ति, तत्कारणतः मन्त्रिणः वेतनम् अधिकं। भवन्तः अपि कार्यं कुर्वन्ति, परन्तु कुशलतया इति एकः प्रश्नः अस्ति। एतदनुगुणं वेतनस्य तारतम्यं भवति इति उक्तवान्। एतत् श्रुत्वा कर्मकराः लज्जाम् अनुभूतवन्तः। पुनः स्वकार्यस्य आरम्भमपि कृतवन्तः। धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।